You are in mute. ॐ श्रीगुरुभ्यो नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बक देवी नारायणि नमोऽस्तु ते। अथ ललिता सहस् श्रीललितात्रिशतीस्तोत्रम्। अगस्त्य उवाच हयग्रीवदया सिन्धो भगवन् शिष्यवत्सला त्वत्तः श्रुतमशेषेण श्रोतव्ययद्यदस्ति तत् रहस्यनाम साहस्रम् अपि त्वत्तः श्रुतं मया। इतः परं मे नास्त्येव श्रोतव्यमिति निश्चयः। तथापि मम चित्तस्य पर्याप्तिर्नैव जायते। का काज्ञार्थः प्राप्य इत्येव शोचयिष्याम्यहं प्रभो। किमिदं कारणं ब्रूहि ज्ञातव्यांशोऽस्ति वा पुनः। अस्ति चेन्मम तद्ब्रूहि ब्रूहीत्युक्ता प्रणम्य तम्। सूत उवाच समाललम्बे तत्पादयुगलन् कलशोद्भवः हयाननो भीतः किमिदं त्विति। मुञ्चेति तञ्चोक्त्वा चिन्ताक्रान्तो बभूव सः चिरविचार्य निश्चिन्वन् वक्तव्यन्नमयेत्यसौ तूष्णीं स्थितः स्मरन्नाज्ञां ललिताम्बाकृतां पुरा प्रणम्य विप्रं स मुनिः तत्पादावत्यजन् स्थितः। वर्षत्रयावधि तथा गुरुशिष्यौ तथा स्थितौ तच्छृण्वन्तश्च पश्यन्तः सर्वे लोकाः सुविस्मिताः। तत्र श्रीललिता देवी कामेश्वरसमन्विता प्रादुर्भूता हयग्रीवं रहस्येवमचोदयत्। श्रीदेवी उवाच आश्वाननावयोः प्रीतिः शास्त्रविश्व शास्त्रविश्वासिनि त्वयि राज्यं देयं शिरो देयं न देया षोडशाक्षरी स्वमातृजारवद्गोप्या विद्यैषेत्यागमा जगुः ततोति गोपनीया मे सर्वपूर्तिकरी स्तुतिः मया कामेश्वरेणापि कृता सङ्गोपिता भृशम् मदाज्ञया वचो देव्यश्चतुर्नाम सहस्रकम् आवाभ्यङ्कथिता मुख्या सर्वपूर्तिकरी स्तुतिः सर्वक्रियाणां वैकल्यपूर्तिर्ज सर्वक्रियाणां वैकल्यपूर्तिर्यज्जपतो भवेत् सर्वपूर्तिकरं तस्मादिदन्नाम कृतं मया तद्ब्रूहि त्वमगस्त्याय पात्रमेव न संशयः पत्नस्य लोपामुद्राख्या मामुपास्तेति भक्तितः अयं च नितरां भक्तः तस्मादस्य वदस्व तत् अमुञ्चमानस्त्वत्पादौ वर्षत्रयमसौ स्थितः एतज्ज्ञातुमतो भक्त्या हितो मे निदर्शनम् चित्तपर्याप्तिरेतस्या नान्यथा सम्भविष्यति
सर्वपूर्तिकरं तस्मादनुज्ञातो मया वदा। सूत उवाच युक्त्युक्त्वान्तरधा इत्युक्त्वान्तरधा दम्भा कामेश्वरसमन्विता अतोत्थाप्य हयग्रीवः पाणिभ्यां कुम्भसम्भवम् संस्थाप्य निकटे वाचम् उवाच वृषविस्मितः। हयग्रीव उवाच कृतार्थोऽसि घटोद्भवा त्वत्समो ललिता भक्तः नास्ति नास्ति जगत्त्रये। येनागस्त्य स्वयं देवी तव वक्तव्यमन्वशात् सञ्चिष्येन त्वया चाहं दृष्टवानस्मि तां शिवम्। यतन्ते यद्दर्शनाय यतन्ते यद्दर्शनाय विष्णीशपूर्वकाः। अतः परन्ते वक्ष्यामि सर्वपूर्तिकरं स्तवम्। यस्य स्मरणमात्रेण पर्याप्तिस्ते धृते रहस्यनाम सहस्रात् अपि गुह्यतमं मुने। आवश्यकं ततोऽप्येतत् ललितां समुपासितुम्। तदहं सम्प्रवक्ष्यामि ललिताम्बानुशासनात् श्रीमत्पञ्चदशाक्षर्याः कादिवर्णान् क्रमान् मुने। पृथग्विंशतिनामानि कथितानि घटोद्भवा। आहत्य नाम्नां त्रिशते सर्वसम्पूर्तिकारिणी रहस्यातिरहस्यैषा गोपनीययतन्त्रतः। तां शृणुष्व महाभागा सावधानेन चेतसा। केवलं नाम बुद्धिस्ते न कार्या तेषु कुम्भजा। मन्त्रात्मकत्वमेतेषां नाम्नां नामात्मतापि च। तस्मादेकाग्रमनसा श्रोतव्यं च त्वया सदा। सूत उवाच युत्युक्त्वा तं हयग्रीवः प्रोचे नाम शतत्रयम्। व्यासः अस्य श्रीललिता त्रिशतिस्तोत्रमहामन्त्रस्य भगवान् हयग्रीव ऋषिः अनुष्टुप् छन्दः। श्रीललिता महात्रिपुरसुन्दरी देवता ऐं बीजं सौः शक्तिः क्लीं कीलकं मम चतुर्विधफलपुरुषार्थे जपे विनियोगः। ध्यानम् अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरी वन्दे। अतः स्तोत्रम् ककाररूपकल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कामनीया कमनीया कलावती कमलाक्षी कल्मषघ्नी करुणामृतसागरा कदम्बकाननावासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटी सौरभ्या कुकुत्तटा कलिदोषहरा कञ्चलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा चैकाक्षर्येकानेकाक्षराकृतिः एतत्तदित्यनिर्देश्य चैकानन्दचिदाकृतिः एवमित्यागमाबोध्या चैकभक्तिमदर्चिता एकाग्रचित्तनिध्याता चैषणा रहितादृता येलसुगन्धि चिकुरा चैनकूटविनाशिनी एकभोगा चैकरसा
चैकैश्वर्यपदायिनी एकातपत्र साम्राज्यप्रदा चैकान्तपूजिता ये धमानप्रभा चैजदनेकजन जगदीश्वरी एकवीरादिसंसेव्या चैकप्रभावशालिनी ईकाररूपा चेशित्रे चेप्सितार्थप्रदायिनी ईदृगित्यविनिर्देश्या चेश्वरत्वविधायिनी ईशानादिब्रह्ममयी चेशित्वाद्यष्टसिद्धिदा ईक्षित्रीक्षणसृष्टाण्डकोटिरीश्वरवल्लभा ईडिता चैश्वराद्दाङ्गशरीरेशादि देवता ईश्वरप्रेरणकरी चेशताण्डवसाक्षिणी ईश्वरोत्सङ्गनिलया चेतिबाधाविनाशिनी इहा विराहिता शक्तिरीशत्स्मितानना लकाररूपा ललिता लक्ष्मी वाणी निषेविता लाकिनी ललनारूपा लसद्दाडिमपाटला ललन्तिका लसत्फाला ललाटनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्यण्डनायिका लक्ष्याद्धा लक्षणागम्या लब्धकामालता तनुः ललामराजदलिका लम्बिमुक्ता लताञ्चिता लम्बोदरप्रसुर्लभ्या लज्जाड्यालयवर्जिता ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीं पदप्रिया ह्रीङ्कारमन्त्रा ह्रीङ्कारलक्षणा ह्रीङ्कारजपसुप्रीता ह्रीं ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा ह्रीङ्कारवाच्या ह्रीङ्कारपूज्या ह्रीङ्कारपीठिका ह्रीङ्कारवेद्या ह्रीङ्कारचिन्त्या ह्रीं ह्रीं शरीरिणी हकाररूपा हलधृत्पूजिता हरिणीक्षणा हरप्रिया हराराध्या हरिब्रह्मेन्द्रवन्दिता हयारूढा सेविताङ्गहृदयमेधा समर्चिता हर्यक्षवाहना हंसवाहना हतदानवा हत्यादिपापशमनी हरिदश्वदिसेविता हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना हरिद्रा कुङ्कुमादिग्धा हर्यश्वाद्यमराचिता हरिकेशसखी हादिविद्या हालमदालसा सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातना सर्वानवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी सर्वाधारा सर्वगता सर्वावगुणवर्जिता सर्वारुणा सर्वमाता सर्वभूषणभूषिता ककारार्था कालहन्त्री कामेशी कामितार्थदा कामसञ्जीविनी कल्या कठिनस्तनमण्डला करभोरुकलानाथमुखी कचजिताम्बुदा कटाक्षस्यन्दी करुणा कपाली प्राणनायिका कारुण्यविग्रहा कान्ता कान्तिधूतजपावलिः कलालापा कम्बुकण्ठे करनिर्जितपल्लवा कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता हकारार्था हंसगतिर्हाटकाभरणोज्ज्वला हारहारी कुचा भोगा हाकिनी हल्यवर्जिता हरित्पतिसमाराध्या हठात्कारहतासुरा हर्षप्रदा हविर्भोक्त्री
हार्दसन्तमसापः हल्लीसलास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी हा हा हू मुखस्तुत्या हानिवृद्धिविवर्जिता हय्यङ्गवीन हृदया हरिगोपारुणां शुका लकाराख्यालता पूज्या लयस्थित्युद्धवेश्वरी लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता लङ्घ्येतराज्ञा लावण्यशालिनी लघुसिद्धिदा लाक्षरस सवर्णाभा लक्ष्मणाग्रजपूजिता लभ्येतरा लब्धभक्तिसुलभा लङ्गलायुधा लग्नचामरहस्तश्री शारदा परिवीजिता लज्जापदसमाराध्या लम्पटालकुलेश्वरी लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः ह्रीङ्कारिणी ह्रीङ्काराद्या ह्रीं मद्या ह्रीं शिखामणिः ह्रीङ्कारकुण्डाग्निशिखा ह्रीङ्कार शशिचन्द्रिका ह्रीङ्कारभास्कररुचे ह्रीङ्काराम्बोध चञ्चला ह्रीङ्कारकन्दाङ्कुरिका ह्रीङ्कारैकपरायणा ह्रीङ्कारदीर्घिका हंसी ह्रीङ्कारोद्यानकेकिनी ह्रीङ्कारारण्यहरिणी ह्रीङ्कारावालवल्लरी ह्रीङ्कारपञ्चरशुके ह्रीङ्काराङ्गणदीपिका ह्रीङ्कारकन्दरासिंही ह्रीङ्काराम्भोजभृङ्गिका ह्रीङ्कारसुमनो माध्वी ह्रीङ्कारतरुमञ्जरी सकाराख्या समरसा सकलागमसंस्तुता सर्ववेदान्ततात्पर्यभूमिः सदसदाश्रया सकला सच्चिदानन्दा साध्या सद्गतिदायिनी सनकादिमुनिध्येया सदाशिवकुटुम्बिनी सकालाधिष्ठानरूपा सत्यरूपा समाकृतिः सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा ककारिणी काव्यलोला कामेश्वरमनोहरा कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा कामेश्वरप्रणयिनी कामेश्वरविलासिनी कामेश्वरततसिद्धिः कामेश्वरमनःप्रिया कामेश्वरप्राणनाथा कामेश्वरविमोहिनी कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी कामेश्वराह्लादकरी कामेश्वरमहेश्वरी कामेश्वरी कामकोटिनिलया काङ्क्षितार्थदा लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः लब्धवृद्धिर्लब्धलीला यौवनशालिनी लब्धातिशय सर्वाङ्गसौन्दर्या लब्धविभ्रमा लब्धरागा लब्धपतिर्लब्धनानागमस्थितिः लब्धभोगा लब्धसुखा लब्धहर्षाभिपूरिता ह्रीङ्कारमूर्ति ह्रीङ्कारसौधशृङ्गकपोतिका ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा ह्रीङ्कारमणिदीपार्चि ह्रीङ्कारतरुषा ह्रीङ्कारपेटकमणिर्ह्रीङ्कारदर्शबिम्बिता ह्रीङ्कारकोशाशिलता ह्रीङ्कारास्थाननर्तकी ह्रीङ्कारसुक्तिका मुक्तामणिः ह्रीङ्कारबोधिता ह्रीङ्कारमयसौवर्णस्तम्भ विद्रुमपुत्रिका ह्रीङ्कारवेदोपनिषद् ह्रीङ्काराध्वरदक्षिणा ह्रीङ्कारनन्दना राम नवकल्पकवल्लरी ह्रीङ्कार हिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा
ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा ध्यानम् अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरी वन्दे। उत्तरपीठिका हयग्रीव उवाच इत्येवन्ते मया ख्यातं देव्या नाम शतत्रयं रहस्यातिरहस्यात्वा गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्त्यक्षराणि नामानि कामेश कथितानि च उभयाक्षरनामानि युभाभ्यां कथितानि वै तदन्यैर्गदितं स्तोत्रम् एतस्य सदृशं किमु ज्ञानेन सदृशं स्तोत्रं श्रीदेवी प्रीतिदायकं लोकत्रयेऽपि कल्याणं सम्भवेन्नात्र संशयः। सूत उवाच इति हयमुखगीतं स्तोत्रराजन्निशम्य प्रगलितकलुषोऽभूच्चित्तपर्याप्तिमेत्य निजगुरुमथनत्वा कुम्भजन्मा तदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगादा। अगस्त्य उवाच अश्वानन महाभागा रहस्यमपि मे वद शिववर्णानि कान्यत्र शक्तिवर्णानि कानि हि उभयोरपि वर्णानि कानि वा वद देशिका इति पृष्टकुम्भजेन हयग्रीवो वदत् पुनः। हयग्रीव उवाच तव गोप्यं किमस्तिह साक्षादम्बानुशासनात् इदं त्वतिरहस्यन्ते वक्ष्यामि शृणु कुम्भजा एतद्विज्ञाय मात्रेण श्रीविद्या श्रीद्विधा भवेत् कत्रयं हद्भयं चैव शैवो भागः प्रकीर्तितः शक्त्यक्षराणि शेषाणि ह्रीङ्कार उभयात्मकः एवौ विभागमज्ञात्वा ये विद्या जपिशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि चतुर्भश शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धं श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशारं चैतानि शक्तिचक्राणि पञ्च च बिन्दुश्चाष्टदलं पद्मं षोडशपत्रकं चतुरस्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणे बैन्दवं श्लिष्टम् अष्टारेष्टदलाम्बुजं दशारयो षोडशारं भूगृहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धं यो जानाति स चक्रवित् त्रिकोणरूपिणी शक्तिबिन्दुरूपपर शिवः अविनाभावसम्बन्धं तस्मात् बिन्दुत्रिकोणयोः एवं विभागमज्ञात्वा श्रीचक्रय्यः समर्चयेत् न तत्फलमवाप्नोति ललिताम्बा न तुष्यति एव जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोति दुर्लभः स्वयं विद्याविशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यम् अशक्तस्तस्य दापयेत् अन्धन्तमः प्रविशन्ति ये विद्यां समुपासते इति श्रुतिरपाहैतान् विद्योपासकान् पुनः विद्यान्योपासकानेन निन्दत्यारुणिकी श्रुतिः
अश्रुता सश्रुता सश्वः यच्चानो योऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ते रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्छेत्याह चारु अस्माल्लोकादमुष्याच्छेत्याह चारण्यकश्रुतिः यस्य नो पश्चिमं जन्म यदि वा शङ्करः स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविद्या तु श्रीविद्या नात्र संशयः न शिल्पादिज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षैकहेतुविद्या सा श्रीविद्यैव न संशयः तस्माद्विद्याविदेवात्र विद्वान् विद्वानितीर्यते स्वयं विद्याविदेदद्याख्यापयेत् तद्गुणान् शुद्धिः स्वयं विद्यारहस्यज्ञः विद्यामाहात्म्यवेद्यपि विद्याविदन्नाचयेच्छेत् को वा तं पूजयेज्जनः प्रसङ्गादितमुक्तन्ते प्रकृतिं शृणुकुम्भजा यः कीर्तयेत् सकृत् भक्त्या दिव्यनामशतत्रयं तस्य पुण्यमहं वक्ष्ये शृणुत्वं कुम्भसम्भवा रहस्य नाम पाठे यत्फलमीरितं तत्फलं कोटिगुणितमेकनाम जपाद्भवेत् कामेश्वरी कामेशाभ्यां कृतन्नाम शतत्रयं नान्येन तुलयेदेतत् स्तोत्रे नान्यकृतेन च श्रियः परम्परा यस्या भाविवाचोत्तरोत्तरं तेनैव लभ्यते चैतत् पश्वच्छ्रेयः परीक्षयेत् अस्या नाम्नां त्रिशक्त्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्रा पद्माभ्यां परिनिःसृता नित्यं षोडशसङ्ख्याकान् विप्रनादौ तु भोजयेत् अभ्याक्तां तिलतैलेन स्नातानुष्णेन वारिणा अभ्यच्च गन्धपुष्पाद्यै कामेश्वर्यादिनामभिः सोपापूपैः शर्कराद्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजयेत् षोडशद्विजान् एवं नित्याचनं कुर्यादादौ ब्राह्मणभोजनं त्रिसती नामभिः ब्रह्मणान् क्रमशोर्चयेत् तैलाभ्याङ्गादिकं दत्त्वा विभवे सति भक्तितः शुक्लप्रतिपदारभ्य पौर्णमास्यवधिक्रमा दिवसे विप्रा भोज्या विंशतिसङ्ख्यया दशभिः पञ्चभिर्वाणी त्रिभिरेकेन वादिनैः त्रिंशत्षष्टिः शतविप्राः सम्भोज्यास्त्रिशतं क्रमात् एवै यः कुरुते भक्त्या जन्म मध्ये सकृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिरा रहस्य नाम साहस्रभोजनेऽप्येवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनं रहस्य नाम साहस्रमहिमा यो मयोदितः सशिकारणुरत्रैका नाम्नो
महिमा नाम्नो महिमवारिदेः वाग्देवी रचिते नाम साहस्ने यद्यदीरितं तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जिपैस्तोत्रैरर्चन्यैर्यः फलं भवेत् तत्फलं कोटिगुणितं भवेन्नाम शतत्रयात् वाग्देवी रचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेश कामेशी कृतेस्मिन् गृह्य तामिते सकृत् संकीर्तनादेवा नाम्नानस्मिन् शतत्रये भवेत् चित्तस्य पर्याप्तिर्न्यूनमन् भवेत् चित्तस्य पर्याप्तिर्न्यूनमन्यानपेक्षिणी न ज्ञातव्यमितोऽप्यन्यन् न जप्तव्यं च कुम्भजा यद्यत् साध्यतमं कार्यं तत्तद्दत्तमिदं जपेत् तत्तत् फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये प्रयोगास्तन्त्रेषु तैस्तैर्यत् साध्यते फलं तत्सर्वं सिद्ध्यति क्षिप्रं नाम त्रिशत कीर्तनात् आयुष्करं पुष्टिकरं पुत्रदौवश्यकारकं विद्याप्रदं कीर्तिकरं प्रदायकं सर्वसम्पत्प्रदं सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्यानां न शतत्रयम् एतज्जपपरो भूयान्नान्यदिच्छेत कदाचन एतत् कीर्तनसन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्तत् पूरयते ध्रुवं तस्मात् कुम्भोद्भवमुने कीर्तयत्वमिदं सदा नापरं किञ्चिदपि ते बोद्धव्यमवशिष्यते इति ते कथितं स्तोत्रा ललिता प्रीतिदायकम् नाविद्या वेदिने ब्रूयान्न भक्ताय कदाचन न शठाय न दुष्टाय नाविश्वासाय कहिचित् यो ब्रूयात् त्रिशतीं नाम्नां तस्यानार्थो महान् भवेत् इत्याज्ञा शाङ्करी प्रोक्ता तस्माद् गोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमं रहस्यनाम सहस्रादपि गोप्यमिदं मुने सूत उवाच एवमुक्त्वा हयग्रीवः कुम्भजन्तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् मग्नमानसः समवर्तत इति श्रीब्रह्माण्डपुराणे उत्तरकाण्डे श्रीहयग्रीवागस्त्य संवादे श्रीललिता त्रिशती स्तोत्रकथनं सम्पूर्णम् श्रीं हरिः ओं सर्वं श्रीललिता देवी पादचरणारविन्दार्पणमस्तु। ओम श्री ललिता त्रिशती पूर्वपीठिका अगस्त्य उवाच हयग्रीववतया सिन्त भगवन् शिष्यवत्सल त्वत्तत्सुतमशेषेण चोदव्य यत्तदस्ति तत् रहस्यनाम सागस्त्रम् अभित्वत्यस्तु तन्मया इतः परं मे नास्त्येव श्रोतव्यमिति निश्चयः तथापि मम चित्तस्य पर्याप्तिर्नैव जायते कार्त्यार्थः प्राप्य इत्येव शोचयिष्याम्यहं प्रभो किमिदं कारणं ब्रूहि ज्ञातव्यां सोऽस्ति वा पुनः अस्ति चेन्मम ब्रूहि ब्रूहित्युक्ता प्रणम्यतं सूत उवाच समाललम्पे तत्पादयुगलङ्कलसोद्भवः हया ननो भीदः किमिदं स्थिति
मुञ्चेति तं चोक्त्वा चिन्ताक्रान्तो बभूव सः शिरविचार्य निश्चिन्वन् वक्तव्यन्न मध्येत्यसौ तूष्णीं स्थितस्मरन्नाज्ञां ललिताम्बा कृतां पुरा प्रणम्य विप्रं स मुनिः तत्पादात्वत्यजन् स्थितः वर्षत्रयावधि तथा गुरुशिष्यौ तथा स्थितौ तच्छृण्वन्तश्च पश्यन्तः सर्वे लोकाः सुचिन्तिता तत्र श्रीललिता देवी कामेश्वर समन्विता प्रादुर्भूता हयग्रीवं रहस्येवमचोदयत् श्रीदेवी उवाच अश्वाननावयोः प्रीतिः शास्त्रविश्वासिनि त्वयि राज्यं देयं शिरो देयं न तेयो षोडशाक्षरी स्वमातृजारवद् गोप्या विद्येशेत्यागमा जगुः ततोऽधिकोत्पनीया मे सर्वपूतिकरी स्तुतिः मया कामेश्वरेणापि कृता साङ्कोपिता पृशम् मता त्वया वचो देव्य चतुर्नाम सकस्रकम् आवाप्याङ्कतिता मुख्या सर्वपूतिकरी स्तुतिः सर्वक्रियाणां वैकल्यपूर्तिर्यच्च पदो भवेत् सर्वपूतिकरं तस्मात् इदं नाम कृतं मया तत्ब्रूहि त्वमगस्ताय पात्रमेव न संशयः मन्त्यस्य लोपामुक्ताख्या मामुपास्तेति भक्तितः अयं च नितरां भक्तः तस्मातस्य वतस्व तत् अमुञ्चमानस्त्वत्पातौ वर्षत्रयमसौ स्थितः एतज्ज्ञातुमतो भक्त्या हितमेव निदर्शनम् चित्तपर्याप्तिरेतस्य नान्यथा सम्भविष्यति सर्वपूतिकरं तस्मात् अनुज्ञातो मयावत सूत उवाच इत्युक्त्वान्तरता दम्भा कामेश्वर समन्विता अतोत्थाप्य हयग्रीवः पाणिभ्यां कुम्भसम्भवम् संस्थाप्य निकटे वाचम् उवाच पृष विस्मितः हयग्रीव उवाच कृतातोऽसि गडोद्भव त्वत्समो ललिता भक्तः नास्ति जगत्त्रये एकनास्त्य स्वयं देवी तव वक्तव्यमन्वशात् सच्चिष्येण त्वया चाहं दृष्टवानस्मि तां शिवां यदन्ते यद्दर्शनाय ब्रह्मविष्मीश पूर्वकाः अतः परन्ते वक्ष्यामि सर्वपूतिकरं स्तवम् यस्य स्मरणमात्रेण पर्याप्तिस्ते भवेत् धृतिः प्रकस्य नाम सा कष्टात् अभिगुह्यतमं मुने आवश्यकन्ततोऽप्येतत् ललितां समुपास्थितुं ततहं सम्प्रवक्ष्यामि ललितां पानुशासनात् श्रीमत्पञ्चदशाक्षर्याः कातिवर्णान् क्रमामुने पृथक् 30 नामानि कथितानि गडोद्भव आगत्य नाम्नां 30 सर्वसम्पूर्तिकारिणी रकस्यातिरकस्यैषा गोपनीया प्रयत्नतः तां शृणुष्व महाभाग सावधानेन चेदसा केवलन्नाम तिस्ते न कार्यातेषु कुम्भच मन्त्रात्मात्मगत्मे तेषां नाम्नामात्मतापि च तस्मात् एकाग्रमनसा शोधव्यं च त्वया सदा सूत उवाच इत्युक्त्वा तं हयग्रीवः प्रोचे नाम शतत्रयम् अथ न्यासः अस्य श्रीललिता त्रिशती स्तोत्र महामन्त्रस्य भगवान् हयग्रीव ऋषिः अनुष्ठुप्छन्दः श्रीललिता महात्रिपुरसुन्दरी देवता ऐं बीजं सौशक्तिः क्लीं कीलकं मम चतुर्विध फलपुरुषार्थे जपे विनियोगः अथ ध्यानं
అతిమధుర చాపకస్తామపరిమితామోత బాణ సౌభాగ్యాం అరుణామతిశయ కరుణామభినవ కుల సుందరీ వందే. శ్రీ లలితా త్రిశతి స్తోత్రం. కకార రూప కళ్యాణి కళ్యాణ గుణశాలిని కళ్యాణ శైల నిలయ కమనీయ కళావతి కమలాక్షి కల్మషగ్ని కరుణామృత సాగర కదంబకాననా వాచ కదంబ కుసుమ ప్రియా గంధర్వ విద్యా కందర్ప జనకాభాంక వీక్షణ కర్పూర వీడి సౌరభ్య కల్లోలిత కుప్తట కలిదోషహర కంచలోచనా కమ్ర విగ్రహ కర్మాదిశాక్షిణీ కారయిత్రీ కర్మ ఫలప్రద ఏకార రూప చైకాక్షర్యేకానేకాక్షరాకృతిః ఏదత్తదిత్య నిర్దేశ్య చైకానందచితాకృతిః ఏవమిత్యాగమా భూత్య చైకభక్తిమదర్చిత ఏకాగ్రచిత్త నిర్ధ్యాత చైషనారహిదాతృత ఏలా చుకంది చికుర చైనకూడ వినాశిని ఏకభోగా చైకరస చైకైర్ష ప్రదాయిని ఏకాదభద్ర సామ్రాజ్య ప్రదా చైకాంత భూజిత ఏదమాన ప్రభా చైజదనకే జగదీశ్వరి ఏక వీరాది సంసేవ్య చైక ప్రాపవశాలిని ఈకార రూపా చేషిత్రి చేప్సిదాత్త ప్రదాయిని ఈతృకీర్త్య వినిర్దేశ్య చేశ్వరత్వ విదాయిని ఈశానాది బ్రహ్మమయీ చేషిత్వాత్యష్ట సిద్ధిత ఈక్షిత్రీక్షణ సుష్టాండ కోటిరీశ్వర వల్లభ ఈటితాచేశ్వరార్థాంక శరీరేషాది దేవత ఈశ్వర ప్రేరణకరీ శతాండవ సాక్షిని ఈశ్వరోత్సంగ నిలయ చేదిబాధా వినాశిని ఈహా విరాహిదా శేష శక్తిరీశ్వర నిదానన అకార రూప లలిత లక్ష్మీవాణి నిషేవిత లాకి నీలలనా రూప లసత్తాడి మట్పాటల లలంతికాల సత్పాల లలాటనయనార్చిత లక్షణోజ్వల దివ్యాంకి లక్షకోట్యంట నాయిక లక్ష్యాత లక్షణాగమ్య లబ్ధమానాల దాతను లలామరాజదలిక లంపిముక్త దలాంచిత లంబోదరప్తూలప్య లజ్జాట్యాలత్రయవర్జిత హ్రీంకార రూప హ్రీంకార నిలయా హ్రీం పద ప్రియా హ్రీంకార బీజ హ్రీంకార మంత్ర హ్రీంకార లక్షణ హ్రీంకార జప సుప్రీత శ్రీమతి హ్రీం విభూషణ హ్రీం శీలా హ్రీం పదారాధ్య హ్రీంకార్వా హ్రీం పదాంపిత హ్రీంకార వాచ్యా హ్రీంకార పూజ్యా హ్రీంకార బీటికా హ్రీంకార వేద్యా హ్రీంకార చింత్యా హ్రీం హ్రీం శరీరిణి హకార రూప కలత్రుద్భూచిత హరినేక్షణ హరప్రియా హరారాధ్య హరిబ్రహ్మేంద్రవందిత అయారూఢా సేవిదాంక్రిర్హయమేధ సమర్చిత హర్యక్షవాహన హంసవాహన హతదానవ హత్యాది పాపశమని హరిదశ్వాది సేవిత హస్తి కుంభోతుంగకుచ హస్తి కృత్తి ప్రియాంకన హరిద్రా కుంకుమాదిక్త హర్షస్వాత్యమరార్చిత హరికేశ సఖీహాతి విద్యాకాలామదాలస సకార రూప సర్వజ్ఞ సర్వేషి సర్వమంగళ సర్వకర్త్రీ సర్వభర్త్రీ సర్వకంత్రీ సనాతన సర్వానవత్యా సర్వాంగ సుందరీ సర్వసాక్షిణి సర్వాత్మిక సర్వసౌఖ్యదాత్రీ సర్వవిమోహిని సర్వాధారా సర్వగత సర్వావగుణవర్జిత సర్వారుణ సర్వమాత సర్వభూషణ భూషిత కకారార్థ కాలహంత్రి కామేషి కామితార్థత కామ సంజీవిని కళ్య కడినత్తన మండల కరపోరు కళానాథ ముఖీ కచజితాంబుత కడాక్షస్యంది కరుణ కబాలి ప్రాణనాయిక
కారుణ్య విగ్రహ కాంత కాంతిదూత జపావలీః కళాలాపాకంబు గంటి కరనిర్జిత పల్లవ కల్పవల్లీ సమభుజ కస్తూరీ తిలకాంచిత అహారార్థ హంసగతిర్ ఆటకాపరణోజ్వల హారహారీ కుచాభోగ ఆహినీహల్యవర్జిత హరిత్పతి సమారాధ్య హఠాత్కారక దాసురా హర్షప్రదాహ విర్భోక్త్రి అర్థసంతమసాపక కల్లీసా లాస్య సంతుష్ట హంసమంత్రాత రూపిణి ఆనో బాధాన నిర్ముక్త హర్షిణీ హరి సోదరీ ఆహా హూహూ ముఖస్తుత్య నిర్వృత్తి వివర్జిత అయ్యం కవీన హృతయ హరిగోపారుణాంశుక లకారాఖ్యాలతా పూజ్య లయతిత్యుద్భవేశ్వరీ లాస్య దర్శన సంతుష్ట లాభాలాభ వివర్జిత అంకేతరాజ్ఞా లావణ్యశాలినీ లఘు సిద్ధిత లాక్షరాసవర్ణాప లక్ష్మణాగ్రజభూజిత లభ్యేతరా లబ్ధ భక్తి సులభాలాకలాయుత లగ్న చామరహస్త శ్రీ శారదా పరివీజిత లజ్జాబద సమారాధ్య లంపటాలకులేశ్వరీ లబ్ధమానాత్ లబ్ధరస లబ్ధ సంపత్సమున్నతి హ్రీంకారిణీ హ్రీంకారాధ్య శ్రీమత్యా హ్రీంశిఖామణి హ్రీంకారకుండాగ్నిశిఖ హ్రీంకార శశిచంద్రికా హ్రీంకార భాస్కర రుచిర్ హ్రీంకారాంబోధ చంచల హ్రీంకార కంతాంకురిక హ్రీంకారైక పరాయణ హ్రీంకార దీర్ఘిహా కంసి హ్రీంకారోద్యాన కేకిని హ్రీంకారారణ్యహరిణి హ్రీంకారావాలవల్లరి హ్రీంకార పంచరసుకి హ్రీంకారాంకణ దీపికా హ్రీంకార కంతరారంసి హ్రీంకార కందరా సింహి హ్రీంకారాంబోజ ప్రింకికా హ్రీంకార సుమనో మాత్వి హ్రీంకార తరుమంజరి సకారాఖ్యా సమరస సకలాగమ సంస్థుత సర్వ వేదాంత తాత్పర్య భూమి సతత సాక్షయ సకలా సచ్చిదానంద సాధ్య సద్గదిదాయిని కనగాది మునిత్యేయ సదాశివ కుటుంబిని సకలాధిష్టాన రూప సత్యరూప సమాకృతికి సర్వ ప్రపంచ నిర్మాత్రి సమానాధిక వర్జిత సర్వోతుంగా సంగహీన సగుణా సకలేష్టత కకారిణి కావ్యలోల కామేశ్వర మనోహర కామేశ్వర ప్రాణనాటి కామేశోత్సంగవాసిని కామేశ్వరాలింగితాంగి కామేశ్వర సుఖప్రద కామేశ్వర ప్రణయని కామేశ్వర విలాసిని కామేశ్వర తపస్సిద్ధి కామేశ్వర మనఃప్రియ కామేశ్వర ప్రాణనాథ కామేశ్వర విమోహిని కామేశ్వర బ్రహ్మ విద్య కామేశ్వర గృహేశ్వరి కామేశ్వరాహ్లాదకరి కామేశ్వర మహేశ్వరి కామేశ్వరి కామకోటి నిలయా కాంక్షితార్థత లకారిణి లబ్ధ రూప లబ్ధతీర్లబ్ధ వాంఛిత లబ్ధ పాప మనోదూర లబ్ధాహంకార దుర్గమా లబ్ధ శక్తిర్లబ్ధ దేహ లబ్ధైశ్వర్య సమున్నతి లబ్ధ వృత్తిర్లబ్ధ లీల లబ్ధ యౌవనశాలిని లబ్ధాదిశయ సర్వాంక సౌందర్యాలబ్ధ విభ్రమా లబ్ధ రాగా లబ్ధ బదిర్లబ్ధ నానాకమస్థితి లబ్ధ భోగా లబ్ధ సుఖ లబ్ధ హర్షాపి పూరిత హ్రీంకారమూర్తి హ్రీంకార సౌద శృంగ కపోదిక హ్రీంకార దుగ్ధాప్తి సుత హ్రీంకార కమలేంతిరా హ్రీంకార మణితీపార్చిర్ హ్రీంకార తరుషారిక హ్రీంకార పేటక మణిర్ హ్రీంకార తర్షబింబిత హ్రీంకార కోశాశిలత హ్రీంకారాస్థాన నర్తకీ హ్రీంకార శుక్తికా ముక్త మణిర్హీంకార బోధిత
ह्रीङ्कारमय सौवर्णस्तम्भविद्रुमपुत्रिका ह्रीङ्कारवेदोपनिषत् ह्रीङ्कारात्वरदक्षिणा ह्रीङ्कारनन्दना रामनवकल्पकवल्लरी ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा श्रीललिता त्रिशती उत्तरपीठिका हयग्रीव उवाच इत्येवन्ते मया ख्यातं देव्या नाम शतत्रयं रकस्यातिरकस्यत्वात् गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्त्यक्षराणि नामानि कामेश कथितानि च उपयाक्षरनामानि शुपाभ्यां कथितानि वै ततन्यैर्कथितं स्तोत्रम् एतस्य सदृशं किमु नानेन सदृशं स्तोत्रं श्रीदेवी प्रीतिदायकं लोकत्रयेऽपि कल्याणं सम्भवेन्नात्र संशयः सूत उवाच इति हयमुखगीतं स्तोत्रराजन्निशम्य प्रकलितकलशो पूजितः पर्याप्तिमेद्य निजगुरुमतनत्वा कुम्भजन्मा तदुक्तम् पुनरहतिहरहस्यं ज्ञातुमेवं जगात अगत्य उवाच Shall I continue, Bhayani? Please. Agastya uvacha. Sorry. Agastya uvacha अश्वाननामहाभाग रहस्यमभिमेवत शिववर्णानि कान्यत्र शक्तिवर्णानि कानि हि उपयोरपि वर्णानि कानि वा वद देशिक इति पृष्टकुम्भजेन हयग्रीवो वदत् पुनः हयग्रीव उवाच तव गोप्यं किमस्तिह साक्षादम्बानुशासनात् इदं त्वतिरगस्त्यन्ते वक्ष्यामि शृणु कुम्भज एतत् विज्ञानमात्रेण श्रीविद्यासिद्धिदा भवेत् कत्रयं चैव शैवोपगः प्रकीर्तितः चत्यक्षराणि शेषाणि ह्रीङ्कारोभयात्मकः एवं विपाकमज्ञात्वा ये विद्याजपशालिनः न तेषां सिद्धिता विद्या कल्पकोटिशतैरपि चतुर्भिः शिवशक्तैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धं श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणञ्च दशकोणत्व्यन्तता चतुर्दशारं चैतानि शक्तिचक्राणि पञ्च च बिन्दुषष्ठस्थलं पद्मं षोडशपत्रकं चतुरश्रं च चत्वारि शिवचक्राण्यनुग्रमात् त्रिकोणे वैन्दवं श्लिष्टम् अष्टारेष्टतलाम्बुजं दशारयो षोडशारं भूगृहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनापावसम्पन्तं यो जानाति चक्रवित् त्रिकोणरूपिणः शक्तिर्बिन्दुरूपपरशिवः अविनापावसम्पन्तं तस्मात् बिन्दुत्रिकोणयोः एव विपाकमज्ञात्वा श्रीचक्रय्यः समर्चयेत् न तत्फलमवाप्नोति ललितां पानुदुष्यति ये च जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोति दुर्लभः स्वयं विद्याविशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै तेयन्ततो ग्राह्यम् अशक्तस्तस्य दा भवेत् अन्तन्तमप्रविशन्ति ये विद्यां समुपासते इति श्रुतिरभागैता
न विद्योपासकान् पुनः विद्यान्योपासकानेव नित्यत्यारुणिकी श्रुतिः अश्रुता सश्रुताश्च यज्जानो येऽप्यज्वनः त्वत्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः विगता इव सयन्ति रश्मभिः समुदीरिता अस्माल्लोकातमुष्माच्चेत्यागचारण्यकश्रुतिः यस्य नोपश्चिमं जन्म यति वा शङ्करः स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैः हेतुविद्यादो श्रीविद्या नात्र संशयः न शिल्पाति ज्ञानयुक्ते विद्वच्छब्द प्रयुज्यते मोक्षैः हेतुविद्या सा श्रीविद्यैव न संशयः तस्मात् विद्याविदेवात्र विद्वान् विद्वानिदीर्यते स्वयं विद्याविदे तत्यात् ख्यापयेतत् गुणान् श्रुतिः स्वयं विद्यारहस्ये यज्ञः विद्यामाहात्म्यवेद्यपि विद्याविदन्नाश्रयेच्चेत् ओ वादं पूजयेज्जनः प्रसङ्गातितमुक्तन्ते प्रकृतं शृणु कुम्भज यकीर्तयेत् सकृद्भक्त्या दिव्यनामशतत्रयम् तस्य पुण्यमहं वक्ष्ये शृणुतव्यं कुम्भसम्भव रहस्य नाम साहस्रपाठे यत् फलमीरितं तत्फलं कोटिगुणितम् एकनाम जपात् भवेत् कामेश्वरी कामेशाभ्यां कृतन्नाम शतत्रयं नान्येन तुलयेते तत् स्तोत्रेणान्यकृतेन च श्रियः परम्परा यस्य भाविवाचोत्तरोत्तरं तेनैव लभ्यते चैतत् पश्चाच्छ्रेयपरीक्षयेत् अस्या नाम्ना त्रिशत्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्र पद्माभ्यां परिनिसृता नित्यं षोडशसङ्ख्याकान् विभ्राणातौ तु भोजयेत् अव्यक्तां तिलकैतेन अव्यक्ताम तिलतैलेन स्नानात्तुष्णेन वारिणा अभ्यर्चगन्धपुष्पाद्यैः कामेश्वर्यादिनामपि सूपाभूपैः शर्कराख्यैः पायसैः फलसंयुतैः विद्यावितो विशेषेण भोजयेत् षोडशद्विजान् एवं नित्यार्चनं कुर्यात् आदौ ब्राह्मणभोजनं त्रिशतीनामभिपश्यात् ब्राह्मणात् क्रमशोचयेत् तैलाप्यङ्गादितं गत्वा विभवे सदि भक्तितः शुक्लप्रतिपदारभ्य पौर्णमास्यवधिक्रमात् दिवसे विभ्रा भोज्या विंशतिसङ्ख्यया दशभिः त्रिभिरेकेन वातिनैः त्रिंशत्षष्टिशतौ विप्राः सम्भोजास्त्रिशतङ्क्रमात् ये वै यः कुरुते भक्त्या जन्म मध्ये स कृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिरा रहस्य नाम साकस्त्रभोजनेऽप्येवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनं रहस्य नाम साकस्त्रमहिमा व्योमयोतितः शशीकरानुरत्रैकनाम्ना महिमवारिते वाक्ते विरचिते नाम साकस्नेयत्यरीतितम् साकस्नेयत्यदीरितं तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जपैः स्तोत्रैर्रचनैर्यत् फलं भवेत् तत्फलं कोटिगुणितं
भवेन्नाम शतत्रयात् वाग्देवी रचिते स्तोत्रे तादृशो महिमायति साक्षात् कामेश कामेशी कृतेऽस्मिन् कृत्य दामिनी सकृत् सङ्कीर्तनादेव नाम्नां नस्मिन् शतत्रये भवेत् चित्तस्य पर्याप्तिर्न्यूनमन्यानवेक्षिणी न ज्ञातव्यमितोऽप्यन्यत् अजप्तव्यं च कुम्भ च यत् सात्यात्मकं कार्यं तत्तत् तत्तत्तमिदं च पेत् तत्तत्तमिदं च वेत् तत्तत् फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये ये प्रयोगा तन्त्रेषु तैस्तैर्यत् सात्यते फलम् तत्सर्वं सिद्ध्यदक्षिप्रं नाम त्रिशतकीर्तनात् आयुष्करं पुष्टिकरं पुत्रदव्यक्ष्यकारकं विद्याप्रदं कीर्तिकरं सुखवित्तप्रदायकं सर्वसम्पत्प्रदं सर्वभोगं भोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्या नाम शतत्रयम् एतज्ज्ञपरो भूयान् नान्यतिश्चेत् कदाचन एतत्कीर्त न सन्तुष्टा श्रीदेवी ललिताम्बिका भक्त्यस्य यत्यदिष्टं स्यात् तत्तत्पूरयते ध्रुवं तस्मादकुम्भोद्भवमुने कीर्तयत् त्वमिदं सदा नापरं किञ्चिदपि ते बोद्धव्यमवशिष्यते इति ते कथितं स्तोत्रम् ललिता प्रीतिदायकं नाविद्या वेदि न ब्रूयान् न भक्ताय कदाचन न षडाय न दृष्टाय न विश्वासाय कर्किचित् यो ब्रूयात् त्रिशतीं नाम्नां तस्या नत्तो महान् भवेत् इत्याज्ञाशाङ्करी प्रोक्ता तस्मात् गोप्यम् इदं त्वया ललिता प्रेरितेनैव अयोक्तं स्तोत्रमुत्तमम् रहस्य नाम सागस्तादपि कोऽप्यमिदं मुने सूत उवाच एवमुक्त्वा हयग्रीवः कुम्भजन्तोपसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्न मानः समवर्तत इति श्रीब्रह्माण्डपुराणे उत्तराखण्डे श्रीहयग्रीवास्य संवादे श्रीललिता त्रिशती स्तोत्रं सम्पूर्णम्। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अथ श्रीललिता त्रिशती स्तोत्रम्। पूर्वपीठिका। अगस्त्य उवाच हयग्रीवदया सिन्धो भगवन् शिष्यवत्सल त्वत्तः श्रुतमशेषेण श्रोतव्यं यद्यदस्ति तत् रहस्य नाम साहस्रम् अपि त्वत्तः श्रुतं मया इतः परं मे नास्त्येव श्रोतव्यमिति निश्चयः तथापि मम चित्तस्य पर्याप्तिर्नैव जायते कार्त्स्न्यर्थः प्राप्य इत्येव शोचयिष्याम्यहं प्रभो किमिदं कारणं ब्रूहि ज्ञातव्यांशोऽस्ति पुनः अस्ति चेन्मम तद्ब्रूहि ब्रूहीत्युक्ता प्रणम्यतं सूत उवाच समालम्बे तत्पादयुगं कलशोद्भवः हयाननो भीतः किमिदं त्विति मुञ्चेति तञ्चोक्त्वा चिन्ताक्रान्तो बभूव सः चिरं विचार्य निश्चिन्वन् वक्तव्यं न मयेत्यसौ तूष्णीं स्थितः स्मरन्नाज्ञां ललिताम्बा कृतां पुरा प्रणम्य विप्रं स मुनिः
तत्पादावत्यजन्न स्थितः वर्षत्रयावधि तथा गुरुशिष्यो तथा स्थितौ तश्च पश्यन्तः सर्वलोकास्तु विस्मिताः तत्र श्रीललितादेवी कामेश्वरसमन्विता प्रादुर्भूता हयग्रीवम् रहस्येवमचोदयत् श्रीदेवी उवाच अश्वाननावयोः प्रीतिः शास्त्रविश्वासिनि त्वयि राज्यं देयं शिरो देयं न देया षोडशाक्षरी स्वमातृजारवत् कोप्या विद्यैषेत्यागमा जगुः ततोऽति गोपनीया मे सर्वपूतिकरी स्तुतिः मया कामेश्वरेणापि कृता साङ्गोपिता भृशं मदाज्ञया वचो देव्यश्चतुर्नाम सहस्रकम् आवाभ्यां कथिता मुख्या सर्वपूतिकरी स्तुतिः सर्वक्रियाणां वैकल्प्यपूर्तियज्जपतो भवेत् सर्वपूतिकरं तस्मात् इदं नाम कृतं मया तद्ब्रूहि त्वमगस्त्याय पात्रमेव न संशयः पत्न्यस्य लोपामुद्राख्या मामुपास्तेति भक्तितः अयं च नितरां भक्तः तस्मादस्य वदस्व तत् अमुञ्चमानस्त्वत्पादौ वर्षत्रयमसौ स्थितः तज्ज्ञातुमतो एतज्ज्ञातुमतो भक्त्या हितमेव निदर्शनं चित्तपर्याप्तिरेतस्य नान्यथा सम्भविष्यति सर्वपूतिकरं तस्मात् अनुज्ञातो मया वद सूत उवाच इत्युक्त्वान्तरधादम्बा कामेश्वरसमन्विता अथोत्थाप्य हयग्रीवः पाणिभ्यां कुम्भसम्भवम् संस्थाप्य निकटे वाचम् उवाच भृशविस्मितः हयग्रीव उवाच कृतार्थोऽसि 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 घटोद्भव त्वत्समो ललिता भक्तः नास्ति नास्ति जगत्त्रये येनागस्त्य स्वयं देवी तव वक्तव्यमन्वशात् सच्छिष्येण त्वया चाहं दृष्टवानस्मि तां शिवाम् यतन्ते यद्दर्शनाय ब्रह्म विष्णीश पूर्वकाः अतः परं ते वक्ष्यामि सर्वपूतिकरं स्तवं यस्य स्मरणमात्रेण पर्याप्तिस्ते भवेद्धृदि रहस्य नाम साहस्रात् अपि गुह्यतमं मुने आवश्यकं ततोऽप्येतत् ललितां समुपासितुं तदहं सम्प्रवक्ष्यामि ललिताम्बानुशासनात् श्रीमत्पञ्चदशाक्षर्याः कार्तिवर्णान् क्रमान् मुने पृथक् विंशतिनामानि कथितानि घटोद्भव आहत्य नाम्नां त्रिशती सर्वसम्पूर्तिकारिणी रहस्यातिरहस्यैषा गोपनीया प्रयत्नतः तां शृणुष्व महाभाग सावधानेन चेतसा केवलं नाम बुद्धिस्ते न कार्यातेषु कुम्भज मन्त्रात्मकत्वमेतैषाम् नाम्नान्नामात्मतापि च तस्मादेकाग्रमनसा श्रोतव्यं च त्वया सदा सूत उवाच इत्युक्त्वा तं हयग्रीवः प्रोचे नाम शतत्रयम् इति श्रीललिता त्रिशतिस्तोत्रम् पूर्वपीठिका सम्पूर्णम् न्यासः ॐ
अस्य श्रीललिता त्रिशतीस्तोत्रमहामन्त्रस्य भगवान् हयग्रीव ऋषिः अनुष्टुप् छन्दः। श्रीललिता महात्रिपुरसुन्दरी देवता। ऐं बीजं सौः शक्तिः क्लीं कीलकं मम चतुर्विधफलपुरुषार्थे जपे विनियोगः। अथ ध्यानम्। अतिमधुरचापहस्तामपरिमितां मोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरीं वन्दे। अथ स्तोत्रम् श्रीमद्वाग्भवकूटम्। ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषग्नी करुणामृतसागरा कदम्बकाननावासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटी सौरभ्यकल्लोलितककुत्तटा कलिदोषहरा कञ्जलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा चैकाक्षर्येकानेकाक्षराकृतिः एतद् एतत्तदित्यनिर्देश्या चैकानन्दचिदाकृतिः एवमित्यागमाबोध्या चैकभक्तिमदर्चिता एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता एला सुगन्धिचिकुरा चैनः कूटविनाशिनी एकभोगा चैकरसा चैकैश्वर्यप्रदायिनी एकातपत्रसाम्राज्यप्रदा चैकान्तपूजिता एधमानप्रभा चैजदनेकजगदीश्वरी एकवीरादिसंसेव्या चैकप्राभवशालिनी ईकाररूपा चेश्चित्री चेप्सितार्थप्रदायिनी ईदृगित्यविनिर्देश्या चेश्वरत्वविधायिनी ईशानादिब्रह्ममयी चेशित्वाद्यष्टसिद्धिदा ईक्षितीक्षणसृष्टाण्डकोटिरीश्वरवल्लभा ईडिता चेश्वराधङ्गीशरीरेशाधिदेवता ईश्वरप्रेरणकरी चेशताण्डव साक्षिणी ईश्वरोत्सङ्गनिलया चेतिबाधा विनाशिनी ईहा विराहिता चेशशक्तिरीशत्स्मितानना लकाररूपा ललिता लक्ष्मीवाणी निषेविता लाकिनी ललनारूपा लसत्ताडिमपाटला ललन्तिका लसत्फाला ललाटनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्यण्डनायिका लक्ष्यार्था लक्षणागम्या लब्धकामालतातनुः ललामराजदलिका लम्बिमुक्ता लताञ्छिता लम्बोदरप्रसूर्लभ्या लज्जाढ्यालयवर्जिता ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीङ्प्रदा ह्रीङ्कारबीजा ह्रीङ्कारमन्त्रा ह्रीङ्कारलक्षणा ह्रीङ्कारजपसुप्रीता ह्रींमती ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराधा ह्रीं गर्भा ह्रीं पदाभिधा ह्रीङ्कारवाच्या ह्रीङ्कारपूज्या ह्रीङ्कारपीठिका ह्रीङ्कारवेद्या ह्रीङ्कारचिन्त्या ह्रीं ह्रीं शरीरिणी हकाररूपा हलधृत्पूजिता हरिणेक्षणा हरप्रिया हराराध्या
हरिब्रह्मेन्द्रवन्दिता हयारूढा सेविताङ्घ्रिर्हयमेधसमर्चिता हर्यक्षवाहना हंसवाहना हतदानवा हत्यादिपापशमनी हरिदश्वादिसेविता हस्तिकुम्भोत्तुङ्गकुचा हस्तिकृत्तिप्रियाङ्गना हरिद्राकुङ्कुमादिग्धा हर्यश्वाद्यमरार्चिता हरिकेशसखी हादिविद्या हालामदालसा सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला सर्वकर्त्री सर्वभर्त्री सर्वहन्त्री सनातना सर्वानवद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी सर्वाधारा सर्वगता सर्वावगुणवर्जिता सर्वारुणा सर्वमाता सर्वभूषणभूषिता ककारार्था कालहन्त्री कामेशी कामितार्थदा कामसञ्जीवनी कल्या कठिनस्तनमण्डला करभोरुः कलानाथमुखी कचजिताम्बुदा कटाक्षस्यन्दिकरुणा कपाली प्राणनायिका कारुण्यविग्रहा कान्ता कान्तिधूतजपावलिः कलालापा कम्बुकण्ठी करनिर्जितपल्लवा कल्पवल्ली समभुजा कस्तूरी तिलकाञ्चिता हकारार्था हंसगतिर्हाटकाभरणोज्ज्वला हारहारिकुचा भोगा हाकिनी हल्यवर्जिता हरित्पतिसमाराध्या हठात्कार हतासुरा हर्षप्रदा हविर्भोक्त्री हार्दसन्तमसापहा हल्ली सलास्य सन्तुष्टा हंसमन्त्रार्थरूपिणी हानोपादाननिर्मुक्ता हर्षिणी हरिसोदरी हा हा हू हू मुखस्तुत्या हानिवृद्धिविवर्जिता हयङ्गवीनहृदया हरिगोपारुणांशुका लकाराख्या पूज्या लयस्थित्युद्भवेश्वरी लास्यदर्शनसन्तुष्टा लाभालाभविवर्जिता लङ्घ्येतराज्ञा लावण्यशालिनी लघुसिद्धिदा लाक्षारससर्वर्णाभा लक्ष्मणाग्रजपूजिता लभ्येतरा लब्धभक्तिसुलभा लाङ्गलायुधा लग्नचामरहस्तश्री शारदा परिवीजिता लज्जापदसमाराध्या लम्पटालकुलेश्वरी लब्धमाना लब्धरसा लब्धसम्पत्समुन्नतिः ह्रीङ्कारिणी ह्रीङ्काराद्या ह्रीन्मद्या ह्रीं शिखामणिः ह्रीङ्कारकुण्डानिशिखा ह्रीङ्कारशशिचन्द्रिका ह्रीङ्कारभास्कररुचिर्ह्रीङ्काराम्भोदचञ्चला ह्रीङ्कारकन्दाङ्कुरिका ह्रीङ्कारैकपरायणा ह्रीङ्कारदीर्घिका हंसी ह्रीङ्कारोद्यानकेकिनी ह्रीङ्कारारण्यहरिणी ह्रीङ्कारावालवल्लरी ह्रीङ्कारपञ्जरशुकी ह्रीङ्काराङ्गणदीपिका ह्रीङ्कारकन्दरासिंही ह्रीङ्काराम्भोजभृङ्गिका ह्रीङ्कारसुमनो माध्वी ह्रीङ्कारतरुमञ्जरी शक्तिकूटं सकाराख्या समरसा सकलागमसंस्तुता सर्ववेदान्ततात्पर्यभूमिः सदसदाश्रया सकला सच्चिदानन्दा साध्या सद्गतिदायिनी सनकादिमुनिध्येया
सदाशिवकुटुम्बिनी सकालाधिष्ठानरूपा सत्यरूपा समाकृतिः सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता सर्वोत्तुङ्गा सङ्गहीना सगुणा सकलेष्टदा ककारिणी काव्यलोला कामेश्वरमनोहरा कामेश्वरप्राणनाडी कामेशोत्सङ्गवासिनी कामेश्वरालिङ्गिताङ्गी कामेश्वरसुखप्रदा कामेश्वरप्रणायिनी कामेश्वरप्रणयिनी कामेश्वरविलासिनी कामेश्वरतपःसिद्धिः कामेश्वरमनःप्रिया कामेश्वरप्राणनाथा कामेश्वरविमोहिनी कामेश्वरब्रह्मविद्या कामेश्वरगृहेश्वरी कामेश्वराह्लादकरी कामेश्वरमहेश्वरी कामेश्वरी कामकोटि निलया काङ्क्षितार्थदा लकारिणी लब्धरूपा लब्धधीर्लब्धवाञ्छिता लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा लब्धशक्तिर्लब्धदेहा लब्धैश्वर्यसमुन्नतिः लब्धवृद्धिर्लब्धलीला लब्धयौवनशालिनी लब्धातिशय सर्वाङ्गसौन्दर्या लब्धविभ्रमा लब्धरागा लब्धपतिर्लब्धदानागमस्थितिः लब्धभोगा लब्धसुखा लब्धहर्षाभिपूजिता ह्रीङ्कारमूर्तिह्रीङ्कारसौधशृङ्गकपोतिका ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा ह्रीङ्कारमणिदीपार्चिह्रीङ्कारतरुशारिका ह्रीङ्कारपेटकमणिह्रीङ्कारदर्शबिम्बिता ह्रीङ्कारकोशाशिलता ह्रीङ्कारास्थाननर्तकी ह्रीङ्कारशुक्तिका मुक्ता मणिर्ह्रीङ्कारबोधिता ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिका ह्रीङ्कारवेदोपनिषद् ह्रीङ्काराध्वरदक्षिणा ह्रीङ्कारनन्दा ह्रीङ्कारनन्दनाराम नवकल्पकवल्लरी ह्रीङ्कार हिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा उत्तरपीठिका हयग्रीव उवाच इत्येवं ते मया ख्यातं देव्या नाम शतत्रयं रहस्यातिरहस्यत्वात् गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्त्यक्षराणि नामानि कामेशकथितानि च उभयाक्षरनामानि युभाभ्यां कथितानि वै तदन्यैर्ग्रथितं स्तोत्रम् एतस्य सदृशं किमु ज्ञानेन सदृशं स्तोत्रं श्रीदेवी प्रीतिदायकं लोकत्रयेऽपि कल्याणं सम्भवेन्नात्र संशयः सूत उवाच इति हयमुखगीतं स्तोत्रराजन्निशम्य प्रगलितकलुषो भूच्चित्तपर्याप्तिमेत्य निजगुरुमथ नत्वा कुम्भजन्मातदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगाद अगस्त्य उवाच अश्वानन महाभाग रहस्यमपि मे वद शिववर्णानि कान्यत्र शक्तिवर्णानि कानि हि उभयोरपि वर्णानि कानि वा वद देशिक इति पृष्टः कुम्भजेन हयग्रीवो वदत् पुनः हयग्रीव उवाच तव गोप्यं किमस्तीह साक्षादम्बानुशासनात् इदं त्वतिरहस्यन्ते वक्ष्यामि शृणु कुम्भज एतद् विज्ञानमात्रेण
श्रीविद्या सिद्धिदा भवेत् कत्रयं हृदयं चैव शैवो भागः प्रकीर्तितः शक्त्यक्षराणि शेषाणि ह्रीङ्कार उभयात्मकः एवं विभागमज्ञात्वा ये विद्या जपशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि चतुर्भिः शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धम् श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशारं चैतानि शक्तिचक्राणि पञ्च च बिन्दुश्चाष्टदलं पद्मं षोडशपत्रकं चतुरश्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणबैन्दवं क्लिष्टं त्रिकोणे बैन्दवं श्लिष्टम् अष्टारेष्टदलाम्बुजं दशारयोः षोडशारं भूगृहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धं यो जानाति स चक्रवित् त्रिकोणरूपिणी शक्तिर्बिन्दुरूप परशिवः अभिनाभावसम्बन्धं तस्माद् बिन्दुत्रिकोणयोः एवं विभागमज्ञात्वा श्रीचक्रै यः समर्चयेत् न तत्फलमवाप्नोति ललिताम्बा न तुष्यति ये च जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोऽति दुर्लभः स्वयं विद्याविशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यम् अशक्तस्तस्य दापयेत् अन्धं तमः प्रवश्यन्ति ये विद्यां समुपासते इति श्रुतिरपाहैतान् विद्योपासकान् पुनः विद्यान्योपासकानेव निन्दत्यारुणिकी श्रुतिः अश्रुता सश्रुतासश्च यज्मानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः तस्माल्लोकादमुष्माच्चेत्याह चारण्यकश्रुतिः यस्य नो पश्चिमं जन्म यदि वा शङ्करः स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविद्या तु श्रीविद्या नात्र संशयः न शिल्पादिज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षैकहेतुविद्या सा श्रीविद्यैव न संशयः तस्माद्विद्याविदेवात्र विद्वान् विद्वान्नितीर्यते स्वयं विद्याविदे दद्याध्यापयेत् तद्गुणान् सुधीः स्वयं विद्यारहस्यज्ञः विद्यामाहात्म्यवेद्यपि विद्याविदन्नार्चयेच्चेत् को वा तं पूजयेत् जनः प्रसङ्गादिदमुक्तं ते प्रकृतं शृणु कुम्भज यः कीर्तयेत् सकृत् भक्त्या दिव्यनामशतत्रयं तस्य पुण्यमहं वक्ष्ये शृणुत्वं कुम्भसम्भव रहस्यनाम साहस्रपाठे यत्फलमीरितं तत्फलं कोटिगुणितम् एकनामजपात्
भवेत्। कामेश्वरी कामेशाभ्यां कृतं नाम शतत्रयं नान्येन तुलयेदेतत् स्तोत्रेणान्यकृतेन च श्रियः परम्परायस्य भाविवाचोत्तरोत्तरं तेनैव लभ्यते चैतत् पश्चाच्छ्रेयः परीक्षयेत्। अस्या नाम्नां त्रिशत्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्रपद्माभ्यां परिनिःसृता। नित्यं षोडशसङ्ख्याकान् विप्रानादौ तु भोजयेत् अभ्यक्तां स्थिलतैलेन स्नातानुष्णेन वारिणा अभ्यर्च गन्धपुष्पाद्यै कामेश्वर्यादिनामभिः सूपापूपैः शर्कराद्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजयेत् षोडशद्विजान् एवं नित्यार्चनं कुर्यादादौ ब्राह्मणभोजनं त्रिशतीनामभिः ब्राह्मणान् क्रमशोर्चयेत्। त्रिशतीनामभिः पश्चाद् ब्राह्मणान् क्रमशोर्चयेत् तैलाभ्यङ्गादिकं दत्त्वा विभवे सति भक्तितः शुक्लप्रतिपदारभ्य पौर्णमास्थिक्रमात् दिवसे दिवसे विप्रा भोज्या 20 दशभिः पञ्चभिर्वापि त्रिभिरेकेन वा दिनैः 30-षष्टिशतं विप्रा सम्भोज्यास्त्रिशतं क्रमात् एवं यः कुरुते भक्त्या जन्ममध्ये सकृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिरा। रहस्य नाम साहस्रभोजनेऽप्येवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनं रहस्य नाम साहस्रमहिमायो मयोदितः शशीकराणुरत्रैकनाम्नो महिमवारिधेः वाग्देवी रचिते नाम साहस्रे यद्यदीरितं तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जपैस्तोत्रैरचनैर्यत्फलं भवेत् तत्फलं कोटिगुणितं भवेन्नाम शतत्रयात् वाग्देवी रचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेश कामेशी कृतेऽस्मिन् गृह्यतामिति सकृत् संकीर्तनादेव नाम्नास्मिन् शतत्रये भवेच्चित्तस्य पर्याप्तिर्न्यूनमन्यानपेक्षिणी न ज्ञातव्यमितोऽप्यन्यन् न जप्तव्यं च कुम्भज यद्यत् साध्यतमं कार्यं तत्तदर्थमिदं जपेत् तत्तत् फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये ये प्रयोगास्तन्त्रेषु तैस्तैर्यत् साध्यते फलं तत्सर्वं सिद्ध्यति क्षिप्रं नाम त्रिशतकीर्तनात् आयुष्यकरं पुष्टिकरं पुत्रदं वश्यकारकं विद्याप्रदं कीर्तिकरं सुखवित्वप्रदायकं सर्वसम्पत्प्रदं सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्या नाम शतत्रयम् एतज्जपपरो भूयान्नान्यदिच्छेत् कदाचन एतत् कीर्तनं सन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्तत्
पूरयते ध्रुवम् तस्मात् कुम्भोद्भवमुने कीर्तयत्वमिदं सदा नाम परं किञ्चिदपि ते बोद्धव्यमवशिष्यते इति ते कथितं स्तोत्रम् ललिता प्रीतिदायकम् नानाविद्यावेदिने ब्रूयान्ना भक्ताय कदाचन नानाविद्यावेदिने ब्रूयान्ना भक्ताय कदाचन न शठाय न दुष्टाय न विश्वासाय कुहर्चित् नाविद्यावेदिने ब्रूयान्ना भक्ताय कदाचन न शठाय न दुष्टाय न विश्वासाय कुहर्चित् यो ब्रूयात् त्रिशतीं नाम्नां तस्यानर्थो महान् भवेत् इत्याज्ञा प्रोक्ता तस्माद् गोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमम् रहस्य नाम साहस्रादपि गोप्यमिदं मुने सूत उवाच एवमुक्त्वा हयग्रीवः कुम्भजन्तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्नमानसस्तमवर्तत इति श्रीब्रह्माण्डपुराणे उत्तराखण्डे श्रीहयग्रीवागस्त्यसंवादे श्रीललिता त्रिशतीस्तोत्रकथनं सम्पूर्णम् हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम्